நட்சத்திரம், குடும்பத்தில் எல்லாரோடைய நாமதேய நட்சத்திரம். மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சதா பலசித்தியர்த்தம் ராஜத்வாரே சர்வகாரிய அனுகூலதா சித்தியர்த்தம் ஆரோக்கிய திருடகாத்திர வஜ்ரசரீராபிவிருத்தியர்த்தம் லோகக்ஷேமார்த்தம் ஸ்ரீ பத்மாவதி ஸ்ரீனிவாச கிருபாகடாட்ச சித்தியர்த்தம் கல்யாண மகோத்சவம் ஆச்சார்ய முகேன அத்ய கரிஷ்யே சர்வம் ஸ்ரீ வெங்கடேஷார்ப்பணமஸ்து. கோவிந்தா.
वृणु यत्ते पवित्रमर्चिषि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वेदपृष्ठाः तया मदन्तसधमाद्येषो वयज्ञस्यामपदयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेने शिरोमयो भोः या वा पृथिवी पयसा पयोभिः दावरी यज्ञे मा पुनीताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभर्तकं रसं सर्वगं सपोतमस्नाति सदिदं मातरिश्वना पावमानीर्य अध्येति ऋषिभिः संभर्तकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमानी स्वस्त्ययनेः सुदुघाहि वयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं पावमानीर्दिशन्तु नः इमल्लोकमसोमं कामान् समर्थयन्तु नः देवी देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घटश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सतोऽद्यामकं हिरण्मयं येन ब्रह्मविदो वयम् ओदं ब्रह्म पुनीमहे इन्द्रस्वनीति सहमा पुनातो सोमस्वस्त्या वरुणस्य मीक्ष्या यमो राजा ब्रह्मणाभिः पुनातु मा यादवेदामोर्जयन्त्या पुनातो भोद्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् सन्नास्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 तीव्रान्तीव्रेणामृतेन मधुमतिं मधुमता सजामसग्सोमेन सोमोशस्यभ्यां पच्चसरस्वत्ते पच्चस्वेन्द्राय सुत्राम्न पच्चस्व परितोषिं ददातु तग्गसोमोजवुत्तमग् हविः अधन्वायो नर्यो अप्सन्तराजुषावसोममन्त्रेभिः वायो भूतपवित्रेण प्रां सोमो अजधृतः इन्द्रश्च यज्ञसखा वायो भूतपवित्रेण प्रत्यं सोमो अजधृतः इन्द्रश्च यज्ञसखा पुनाते ते परिष्वतङ्गसोमङ्गसूर्यजदुहिता वारेण तस्वतना
ब्रह्मक्षत्रं पावते तेजायन्द्रयज्ञदुराजा सोमसुतासुतोमदाय शुक्रेण देवदेवता प्रवृद्धिरसेनान्नं यजमानाय देहि सुविधं गजवमन्दो जवं सत्यदादाञ्जनपूर्वं वियोज इह येषां गुणखभोजानान् एव रकेशो नमावक्तन्न जग्मः पयामरेहेतशस्यभ्या अन्त्वदरस्वत्ते त्वेन्द्रायत्वा सुत्राम्ने एष तेजो निस्तेजासेत्वा वीर्यायत्वा बलायत्वा नानाहिव अन्देवहेतग्गसदस्कृतं मासग्गशिक्षातां परमें व्योमन्न सुरात्तमदे दुष्पिणे सोमाये समामाहिग्गसि स्वांयोनिमा विशन्ते पयामरेहेतस्याश्विनं तेजश्चारच्छतं वीर्यमयीन्द्रं बलम् एष तेजो निर्मोदायत्वानन्दायत्वा महासेत्वा तेजो तेजोमये देहि वीर्यामसि वीर्यं मये देहि बलामसि बलं मये देहि मये देहि मन्युराजमन्यं मये देहि सहो मये देहि या व्याघ्रं विशोचकौभव्रकं च रक्षति शेरं पादतृणङ्गसग्गहग्गसेमं पात्वङ्गः यदा पिपेशमातरं पत्रप्रमोदितो धयन् एतत्तदग्ने अरुणो भवाम्यः तौ पितरौ मया सम्प्रदत्तु सम्मा भद्रेण भृङ्क्त विपृतस्तविमा पापेन भृङ्क्त देवायज्ञमातन्वत भेषजं भिषजाश्विना वाच सरस्वते भिषगेन्द्रायेन्द्रियाणि ददातः दीक्षायेरोपग्गसर्पाणि प्रायनेयश्चतोक्मानि त्रयश्चारूपग्गसोमज्जलाजासोमाग्गसवो मधु आदित्यरूपं मातरं महावीरस्य नग्नहोः रूपमोपसदामेतद्तिस्रो रात्रे सुरासुत सोमस्य रूपं क्रीतस्य परिषद्परे सिद्धते अश्यभ्यां दुग्धं भेषजमिन्द्रायेन्द्रग्गसरस्वत्य आसन्दे रूपग्गराजासन्दे वेद्ये कुम्भेतो राधाने अन्तार उत्तरवेद्यारूपं कारोदरोऽभिषगे वेद्या वेदितमाप्यते परगिषा बर्हिरिन्द्रियं यूपेन योपाप्यते प्रणेतो अग्निरग्निना अवर्धनं यतस्विनाग्नेध्रं यद्धरद्वते इन्द्रायेन्द्रगदत्कृतं पत्नेतालङ्कारगावत्यः प्रैषभिप्रेषणाप्नोत्याप्रेभिराप्रेर्यज्ञस्य प्रजाजेभिरणजान्वाषट्कारेभिराहुतिः पशुभिः पशूनाप्नोति प्रोलासैर्हवेग्यस्य छन्दोभिच्चामिधेनेर्याज्याभिर्वषट्कारान् धानाङ्कारं प्रसक्तावपरे वापपयो दधी सोमश्च रूपग्ग अभिषामिक्षावाजेनं मधु धानानाङ्गरूपं कुवालं परे वापस्य गोधूमाः सक्तो नाङ्गरूपं वधारमुपवाकाङ्करं पश्य पजातो रूपं युध्यवादध्नो रूपं कर्कन्धोनि सोमश्च रूपं वाजेनङ्गसौम्यस्य रूपमामिक्षा आश्रावयेति स्तोत्र्या प्रत्याश्रावो अनुरूपः यजेति धायारूपं राघाताय यजामहाः अर्धरजैरुत्तानाङ्गरूपं पदैराप्नोति निविदाः प्रणवे शस्त्राणाङ्गरूपं पयासा सोमाप्यते अश्रुभ्यां प्रातःश्रवणमन्त्रेण इन्द्रं माद्यं दिनं वैर्त्वदेवग्गदरद्वद्यादतेजामां तग्गसवानं वायव्यैर्वायव्यान्याप्नोति सतेन द्रोणकलशं कुम्भेभ्यां वृणासुते तालेभिस्तालेराप्नोति यजर्भिराभ्यन्ते ग्रहैस्तोमाश्च विष्टोतिः छन्दोभिरुत्ता सूत्राणि साम्ना आवभृताप्यते लाभिर्पक्षाणाप्नोति सोक्तवाकेनाशिषाः यय्युनापत्ने संयाजान्तमिष्टयजुषा तद्गत्तां रतेन दीक्षामाप्नोति दीक्षया आप्नोति दक्षिणां दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवे ब्रह्मणा गतं तदेतत्सर्वमाप्नोति यज्ञसोत्रामणे सुते
पुरावन्तं परगिषदग्ग सुवीरं यज्ञज्ञ हिन्वन्त्यमघिषा नमोभिः तदानाः सोमं दिवि देवता सुमदेवेन्द्रं यजमानाः स्वर्गाः यस्ते रथः सम्भृतवोषधेटतोमध्यतट्पद्वराजासुतज्ज ते राजन्वयजमानं मदेरनतरस्वदेवच्युराजेन्द्रामग्निं यमच्युरा नमो चेरासुराततरस्वत्तचो राजेन्द्रयाय इमं दग्गचक्रं मदो मन्दविन्दग्गतो मङ्गराजानमिह भक्षयामि यतत्रालिप्तग्गरचरतु तत्र यदन्ध्रो अपि पश्चेभिः अहं तदच्चमनादजुवेरतो मङ्गराजानमिह भक्षयामि पितृभ्यः स्वधायिभ्यः स्वधा नमः पितामहेभ्यः स्वधायिभ्यः स्वधा नमः प्रपीतामहेभ्यः स्वधायिभ्यः स्वधा नमः अक्षन् पितरो मे वदन्तपितरो ते द्रुपन्तपितराः पितारस्सुन्दद्धाम् पुनन्तो मा पितरस्सोम्यादः पुनन्तो मा पितामहः पुनन्तो प्रपीतामहाः पवित्ररसतायुष पुनन्तो मा पितामहः पुनन्तो प्रपीतामहाः पवित्ररसतायुष विश्वमाजुर्विष्णवै अग्नायो अग्गोडभवदादवोर्जमिषं जनः आरेभादस्वदच्छुनाम् पुनन्तो मा देवजनाः पुनन्तो मनासधियाः पुनन्तो विद्वाभूतान जाता वेद पुनेहि मा पवित्रेण पुनेहि मा शुक्रेण देवदेद्यात् आग्नेः गत्वा गतो गरणो यत्ते पवित्रमर्चिष्यग्निवितादवन्तर ब्रह्मतेन पुनातु मा भवामानश्चोद्यन पवित्रेणविचर्षणिः यप्पोधा च पुनातु मा भाभ्यां देवतविदः पवित्रेण तपेन च मां पूर्णिः विश्वदाः वैश्वदेवी पूर्णति देव्यागाद्यज्जामिमा भगवत्तन्वो वीतवृष्टाः तया मदन्ततमादेडुभयगज्जामुपताजोरयीनाम् येषामानात्समानतः पितरो यमराज्य तेषाल्लोकस्वधारमो यज्ञो देवेषु कल्पताम् येषामानात्समानतो जीवा देवेषु मामकाः तेषाग्रश्रेर्मये कल्पतामस्मिन् लोके शतग्रसमाः द्वे श्रुति आषडवं पत्रेणामहं देवानामुतमध्यानाम् ताभ्यामिदं विद्वमेदत्वमेदयदन्तरा पितरं मातरं च इदग्गहविप्रजनानं मे अद्युतसा वीरग्गदर्वागणग्गस्वद्दय आत्मधने प्रजाधने पशुधने लोकधन्यापजधने अग्निप्रजां बाहुलां मे करोद्वन्नं पयोरेतो आत्मासु दत्ता धीरतामवार उत्तरासमुन्मध्यमा पितरः सौम्यासाः असौम्ययरा विकारे तज्ञात्तेन वन्तपितरो हवेषु तद्घोषो प्रत्येकितो वनेषात्वग्गरदिष्टमनोषिपन्थां तव प्रणीते पितरो न जिन्दो देवेषु तत्रामपजन्त धीराः प्रजायिनः पितरः सोमपूर्वे कर्माणि चक्रपावमानधीराः वन्वन्नवादपरिधेर्गरपोर्णवीरेभिरश्चैर्मघवा तद्गोषो पितृपित्संविधानो नुद्याभा पृथिवी आतातन्ताम् तस्मै दयन्त अभिजाविदेमयज्ञस्यामुपताजोरयीनाम् बर्हेणतः पितरवोत्यर्वागिमावो अव्याजागमायषध्वम् तागता बाधासन्तामेणाता नः संयोरारपोददत उपाहूता पितरः सौम्यासो बर्हिष्येष्णदशप्रियेषु तागमन्तते कश्रो मन्तते भ्रुवन्तते एवं तस्मान् आहं पितृंशो वितत्रा अविच्यनपादं च विक्रमानं च विष्णोः वर्गिषतो ये सुतया तुदश्च पचन्त वित्तैगागामिष्टाः अग्निष्वात्ता पितरयेह गच्छद सदः सदः सुप्रणेतयः अत्ता अवेयज्ञप्रयातान वर्गिष्यता आरयज्ञ सर्वा वीरं ददातन आयन्तन पितरः सौम्यासो अग्निष्वात्ता पतिभिर्देवजानैः अस्मिन्यज्ञे तदयामदन्तो दिभ्रुवन्तु ते एवं तस्मान् ये अग्निष्वात्ता ये अनग्निष्वात्ता मध्ये दिवस्वतया मादयन्ते तेभ्यः स्वरालजोलेति मेतां यातावसं गन्वन् तर्पयाति अग्निष्वात्तान् ऋतमतो अवामहे नाराशग्गसेषोमपीतं य आसुः तेन विप्रादस्य कवा भवन्तवयज्ञस्यामुपताजोरयीनाम् आज्याजानो दक्षिणतो निषद्येवं यज्ञमभिक्रीणेत विश्वे माहिद्गजष्टपतरक्केनाजन्नो यद्वागपुरुषतः कराम
आसीनादो अरुणेन उपस्थे रजन्तत्तदाजुषे मत्याय पुत्रेभ्यपितरत्तवच्च प्रयच्च तदैहोर्जं ददात यमग्ने कव्यवाहनत्तं षण्मन्यादे रजम् तन्नागेर्भिः श्रवाय्यं देवत्रापाणयायुजम् यो अग्निकौ व्यवाहनपितॄन्नक्षादिताबुधाः वेदो हव्यानि वोचति देवेभ्यश्च पितृभ्यः त्वमग्नेळितो जातवेदो बाड्ढव्यानि सुरभीने गत्वे राधा पितृभ्यस्तु धयाते क्षण्णद्युत्वं देव प्रयाता अभिज्ञासि इदं पितृभ्यो नमो सज्जय पूर्वादोज उपारादयोः ये पार्थे वेदश्च श्रद्धा एव नूनग्रसुवृजनादिवृक्ष ये चेह पितरो ये च हयागच्च विद्मया ओजनप्राविद्मा संवेत्तैति ते जातवेदस्वधाभिर्यज्ञग्रसुकृतं जुषस्व अथा यथा नपितरपरास प्रत्रादो अग्नरतमाजुषाणाः रुचेदायन्ते देदवन्तदा दक्षामा भिन्दन्तो रणिरपौव्रण्ण उषन्तद्वानते एवङ्कसन्तत्वमे धीमहि उषन्नो सतावाह पितॄन्नभिषे अर्तावे अपाम्पेन नमो जराजेन्द्रोदावर्तयः विश्वा अयजास्पृदाः सोमो राजामदग्गसतरे देशेणाजगान् मृत्यं ततेना सत्यमन्द्रियं विपानग्गशुक्रमन्दादयन्द्रचेन्द्रियमिदं पजोमृतं मधु अद्भक्षीरं व्यापत्कृङ्गाङ्गरतो धिया ततेना सत्यमन्द्रियं विपानग्गशुक्रमन्दादयन्द्रचेन्द्रियमिदं पजोमृतं मधु सोमामध्यो व्यापच्छन्दताग्गषट् ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रचेन्द्रियमिदं पजोमृतं मधु अन्नात्मसो सम्ब्रह्माणाव्यापक्षत्रं पयस्तोमं प्रजापाति ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पजोमृतं मधु रेतोमूत्रं विजाहाति योनिं प्रविशतीन्द्रिय गर्भो जरायुनावृतवुल्बं जगाति जन्माना ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पजोमृतं मधु दृष्ट्वा रूपे व्याकारो सत्याहृते प्रजापातिः अश्रद्धामठते दादा श्रद्धाज्ञासत्य प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पजोमृतं मधु वेदेन रूपे व्यापवत्सुता शतौ प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पजोमृतं मधु दृष्ट्वा पारिद्रुतो रथग्गशुक्रेण शुक्रं व्यापवत्पयस्तोमं प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु शीशेन तन्त्रं मनस मनीषिणा ओर्णासोत्रेण कवयो भजन्ति अश्विना यज्ञग्गसावितरस्वतेन्द्रस्वरूपं वरुणोऽभिषज्जन् ततश्च रूपमदग्गदते वित्तिश्रोता दुर्देवताः सग्गरराणाः लोमानतट्पैर्बहुदानदोग्मा वित्तगजमा भवन्नलाजाः तदश्विना विडजा रुद्रवर्तने सरस्वते वयति वेदो अन्तारम् अस्ते मज्जानं मातरेकारोदरेण ददातो गवान्तुजि सरस्वते मनादा वेदलं वदना सत्याभ्यां वयदरसतं वपुः रथं परिच्युतानरोः इदं नग्नवृत्तिरस्ततारन्नवेम पयासा शुक्रमतं जनित्रग्गसुराजामूत्राज्जनयन्तरेताः अपामादिन्दुर्मतिं बाधमाना ऊवज्यं वादग्गसभ्यं तदारात् इन्द्रसूत्रामाहृदायेन सत्यं पौरोलासेन सपिता जाना एकक्लोमानं वरुणोऽभिषज्जन्मतस्त्रयवायव्यैर्णमेनादिवित्तम् आन्ध्राणस्तालेर्मधुपिण्डमानाकुदा पात्रानुसुतुगाणधेनुः तेन च पत्रन्न प्लेहादते विरासन्तेनावेरुदरन्न माता कुम्भो वा निष्ठज्जानदासते पर्यस्मन्नग्रेयोऽन्याङ्गर्भो अन्तः राजर्वक्ततदारवच्चोदहेन कुम्भे सुधां पितृभ्याः मुखग्गसदस्तिरयुत्सतेन दिक्वा पवित्रामत्युनाथं सरस्वती शप्पन्नपाजुर्पिटगज्जवालो वच्चर्णदेवो अराधादरश्वि अश्विभ्यां चक्षुरमतं ग्रहाभ्यां चागेन तेजो अभिषासतेन पक्ष्मानि गोधूमैकुबालेरुतानि पेधो न शुक्रमसीतं वदाते अविर्नमेषो न च वीर्याय प्राणस्य पन्त अमृतो ग्रहाभ्याम् सरस्वत्यपवाकैर्व्यानन्नस्यानि बर्हिर्पदारैर्जजान इन्द्रश्च रूपं वृषभो बलाय कर्णाभ्याग्श्रोत्रामृतं ग्रहाभ्यां
यवानपरिगिर्भ्रुविकेसाराणि कर्कन्दो यज्ञ मधुधारकं मुखात् आत्मन्नुपस्तेन विकश्चलोमुखे श्मश्रोणिनव्याघ्रलोमा केशानशीर्षन्यदासे श्रियेशिकाशिग्श्चलो मत्विषेरिन्द्रियाणि अङ्गान्यात्मजातदस्विनात्मन्दे सरस्वती इन्द्रश्चरूपग्रतमानमायच्छन्द्रेण ज्योतिरमुदन्तधानाः सरस्वतीयोऽन्याङ्गर्भामन्तरश्चभ्यां पत्न्यसुकृतं विपर्ति अपाङ्गरसेन मरो नौनसाम्नेन्द्रग्श्रियै जनयन्नप्सुराजा तेजःपशूनाङ्गहविरिन्द्रियावत्परितृतापजातारकं मधु अश्वभ्यां दुग्धं विडजा सरस्वत्या सुता सुताभ्यामतः शोभयुन्धुः चतुर्होतॄणाञ्चतुर्होतृत्वमिति यदेवैष चतुर्धा होतारः तेन चतुर्होतारः तस्माच्चतुर्होतारोच्यन्ते तच्चतुर्होतॄणाञ्चतुर्होतृत्वं सोमो वै चतुर्होता अग्निः पञ्चहोता धाता षड्होता इन्द्रः सप्तहोता प्रजापतिर्दशहोता एवं चतुर्होतॄणामृद्धिं वेद शुद्धाच्चैव येषामेवं बन्धुतां वेद बन्धुमान् भवति येषामेवं क्लृप्तिं वेद कल्पते स्मै येषामेवमायतनं वेद आयतनवान् भवति येषामेवं प्रतिष्ठां वेद प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता अथ कस्मात् चतुर्होतारौच्यन्त इति इन्द्रो वै चतुर्होता इन्द्रः खलु वै श्रेष्ठो देवतानामुपदेशनात् एवमिन्द्रः श्रेष्ठं देवतानामुपदेशनात् वेद वसिष्ठः समानानां भवति तस्मात् श्रेष्ठमायन्तं प्रथमेनैवानुबुध्यन्ते अयमागन्ने अयमवासादिति कीर्तिरस्य पूर्वा गच्छति जनतामायतः अतो येनं प्रथमेनैवानुबुध्यन्ते अयमागन्ने अयमवासादिति दक्षिणां प्रतिग्रहीष्यान् सप्तदशकृत्वोपान्यात् आत्मानमेव समिन्धे तेजसे वीर्याय अथो प्रजापतिरेवैनां भूत्वा प्रतिगृह्णाति आत्मनो नार्चै यद्येनमार्तिज्याद्वृतकं सन्तन्नरहरेरन् आग्नेध्रे जुहुजाद्दशहोतारं चतुर्गृहीतेनाज्येन पुरस्तात् प्रत्यङ्तिष्ठन् प्रतिलोमं विग्राहं प्राणानेवास्योपदासयति यद्येनं पुनरुपशिक्षेयुः आग्नेध्रेव जुहुजाद्दशहोतारं चतुर्गृहीतेनाज्येन पश्चात् प्राणासीनः अनुलोममविग्राहं प्राणानेवास्मै कल्पयति प्रायश्चित्तीवाग्भूतेत्यर्थमुखे जुहोति ऋतूनेवास्मै कल्पयति कल्पन्ते स्मार्तवः क्लुप्तास्मार्तव आयन्ति षड्ढोता वै भूत्वा प्रजापतिरिदगं सर्वमसृजत समनो सृजत मनसोऽधिगायत्रीमसृजत यद्गायत्रीं यसार्च्छत् कामालभत गायत्र्या अधिछन्दागस्य सृजत
छन्दोभ्योऽधिसाम तत्सामयसाक्षत् दालभदा साम्नो धियजोगस्य सृजदा यजर्भ्योऽधिविष्णुं तद्विष्णुं यसाक्षत् तमालभता विष्णोरध्योषधीरसृजदा ओषधीभ्योऽधिसोमं तत्सोमं यसाक्षत् तमालभता सोमादधिपशूनसृजदा पशुभ्योऽधीन्द्रं तदिन्द्रं यसाक्षत् तदेनन्नादिप्रावदा इन्द्रैव यशस्वी भवति य एवं वेद नैनं यशोऽधिप्रच्यवते यद्वा इदं किञ्च तत्सर्वमुत्थान एवाङ्गिरसप्रत्यगृह्णात् तदेनं प्रतिगृहीतन्नाहिनत् यत्किञ्च प्रतिगृह्णीयात् तत्सर्वमुत्थानस्त्वाङ्गिरसप्रतिगृह्णात् वित्येव प्रतिगृह्णीयात् इयं वा उत्थानाङ्गिरसः अनयैवैनत्प्रतिगृह्णाति नैनकं हिनस्ति बर्हिषात् प्रतीयात् गां वा स्वं वा एतद्वै पशूनां प्रियं धाम प्रियेणैवैनं धाम्ना प्रत्येति यो वा अविद्वान् निवर्तयते विशीर्षा सुपाप्मामुष्मिन् लोके भवति अथ यो विद्वान् निवर्तयते सशीर्षा विपाप्मामुष्मिन् लोके भवति देवता वै सप्तपुष्टिकामान्यवर्तयत अग्निश्च पृथिवी च वायुश्चान्तरिक्षं च आदित्यश्च द्यौश्च चन्द्रमाः अग्निन्यवर्तयत सहस्रमपश्यत् पृथिवीन्यवर्तयत सौषधीभिर्वनस्पतिभिरपश्यत् वायुर्न्यवर्तयत समरीचिभिरपश्यत् अन्तरिक्षन्यवर्तयत तद्वयोभिरपश्यत् आदित्योऽन्यवर्तयत स रश्मिभिरपश्यत् द्यौर्न्यवर्तयत सा नक्षत्रैरपश्यत् चन्द्रमान्यवर्तयत सोऽहोरात्रैरर्धमासैर्मासैरऋतुभिः संवत्सरेणापश्यत् तान् पोषान् पश्यति यागस्ते पुष्यन् य एवं विद्वान् च वर्तयते परिच तस्य वा अग्नेर्हिरण्यं प्रतिजग्रहुषः अर्धमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै सोऽर्धमिन्द्रियस्यात्मन्नुपाधत्त अर्धमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् हिरण्यं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति अर्धमस्येन्द्रियस्यापक्रामति तस्य वै सोमस्य वासप्रतिजग्रहुषः तृतीयमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै स तृतीयमिन्द्रियस्यात्मन्नुपाधत्त तृतीयमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् वासप्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति तृतीयमस्येन्द्रियस्यापक्रामति तस्य वै रुद्रस्य गां प्रतिजग्रहुषः चतुर्थमिन्द्रियस्यापाक्रामत् तामेतेनैव प्रत्यगृह्णात् तेन वै स चतुर्थमिन्द्रियस्यात्मन्नुपाधत्त चतुर्थमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् गां प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति चतुर्थमस्येन्द्रियस्यापक्रामति तस्य वै वरुणस्याश्वं प्रतिजग्रहुषः पञ्चममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स पञ्चममिन्द्रियस्यात्मन्नुपाधत्त पञ्चममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वानश्वं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति पञ्चममस्येन्द्रियस्यापक्रामति तस्य वै प्रजापतेः पुरुषं प्रतिजग्रहुषः षष्ठमिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स षष्ठमिन्द्रियस्यात्मन्नुपाधत्त षष्ठमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् पुरुषं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति षष्ठमस्येन्द्रियस्यापक्रामति तस्य वै मनोस्तल्पं प्रतिजग्रहुषः सप्तममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स सप्तममिन्द्रियस्यात्मन्नुपाधत्त सप्तममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वागस्तल्पं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति सप्तममस्येन्द्रियस्यापक्रामति तस्य वा उत्थानस्याङ्गिरसस्य प्राणप्रतिजग्रहुषः अष्टममिन्द्रियस्यापाक्रामत्
तदेतेनैव प्रत्यगृह्णात् तेन वै सोऽष्टममिन्द्रियस्यात्मन्नुपाधत्त अष्टममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् प्राणप्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति अष्टममस्येन्द्रियस्यापक्रामति यद्वा इदं किञ्च तत्सर्वमुत्थान एवाङ्गिरसप्रत्यगृह्णात् तदेनं प्रतिगृहीतन्नाहिनत् यत्किञ्च प्रतिगृह्णीयात् तत्सर्वमुत्थानस्त्वाङ्गिरसप्रतिगृह्णात्वित्येव प्रतिगृह्णीयात् इयं वा उत्थानाङ्गिरसः अनयैवैनत्प्रतिगृह्णाति नैनकं हिनस्ति ब्रह्मवादिनो वदन्ति यद्दशहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन प्रजा असृजन्तेति प्रजापतिना वै ते गृहपतिनाह्नुवन् केन प्रजा असृजन्त यच्चतुर्होदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन औषधीरसृजन्तेति सोमेन वै ते गृहपतिनाह्नुवन् केन औषधीरसृजन्त यत्पञ्चहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केनैभ्यो लोकेभ्यो सुरान् प्राणुदन्त केनैषां पशून वृञ्जतेति अग्निना वै ते गृहपतिनाह्नुवन् तेनैभ्यो लोकेभ्यो सुरान् प्राणुदन्त तेनैषां पशून वृञ्जत यत्षड्ढोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केनर्तो न कल्पयन्तेति धात्रा वै ते गृहपतिनाह्नुवन् तेनर्तो न कल्पयन्त यत्सप्तहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन सुवरायन् केनेमान् लोकान् समतन्वन्निति अर्यम्णा वै ते गृहपतिनाह्नुवन् तेन सुवरायन् तेनेमान् लोकान् समतन्वन्निति एते वै देवा गृहपतयः तानुय एवं विद्वान् अप्यन्यस्य गार्हपते दीक्षते अवान्तरमेव सत्रिणा वृह्णोति यो वा अर्यमणं वेद दानकामा अस्मै प्रजा भवन्ति यज्ञो वा अर्यमा आर्यावसतिरिति वै तमाहुर्यं प्रशंसन्ति आर्यावसतिर्भवति एवं वेद यद्वा इदं किञ्च तत्सर्वं चतुर्होदारः चतुर्होदृभ्योऽधियज्ञो निर्मितः स य एवं विद्वान् विवदेत अहमेव भूयो वेद चतुर्होत्रेण वेदेति सख्येव भूयो वेद चतुर्होत्रेण वेद यो वै चतुर्होतॄणागुं होतॄन् वेद सर्वासु प्रजास्वन्नमत्ति सर्वादिशोऽभिजयति प्रजापतिर्वैदसहोतॄणागुं होता सोमश्चतुर्होतॄणागुं होता अग्निः पञ्चहोतॄणागुं होता धाता षड्होतॄणागुं होता अर्यमा सप्तहोतॄणागुं होता एते वै चतुर्होतॄणागुं होतारः तान् य एवं वेद सर्वासु प्रजास्वन्नमत्ति सर्वादिशोऽभिजयति प्रजापति प्रजा सृष्ट्वा व्यस्रगं सदा सहृदयं भूतोऽसयत् आत्मनः इत्याह्वयत् आपप्रत्यशृण्वन् ता अग्निहोत्रेणैव यज्ञकर्तनोपपर्यावर्तन्त ताः कुसिन्धमुपवहन् तस्मादग्निहोत्रस्य यज्ञकर्तोः एकऋत्विक् चतुष्कृत्वाह्वयत् अग्निर्वायुरादित्यश्चन्द्रमाः ते प्रत्यशृण्वन् ते दर्शपूर्णमासाभ्यामेव यज्ञकर्तनोपपर्यावर्तन्त तोपौहग्गश्चत्वारि अङ्गानि तस्माद्दर्शपूर्णमासयोर्यज्ञकर्तोः चत्वार ऋत्विजः पञ्चकृत्वाह्वयत् वसव प्रत्यशृण्वन् ते चातुर्मास्यैरेव यज्ञकर्तनोपपर्यावर्तन्त तोपमहल्लोपच्छवीं मागुं समस्यमज्जानम् तस्माच्चातुर्मास्यानां यज्ञकर्तोः पञ्चर्त्विजः षट्कृत्वाह्वयत् ऋतवः प्रत्यशृण्वन् ते वसुबन्धेनैव यज्ञकर्तनोपपर्यावर्तन्त तौपौहांस्तनाभाण्डौ शिष्णमवाञ्चं प्राणं तस्मात् वसुबन्धस्य यज्ञकर्तोः षड्ऋत्विजः सप्तकृत्वाह्वयत् होत्रा प्रत्यशृण्वन् ता सौम्येनैवाध्वरेण यज्ञकर्तनोपपर्यावर्तन्त
तावौहान् सप्तशीर्षण्यान् प्राणान् अस्मात् सौम्यस्याध्वरस्य यज्ञकृतोः सप्तहोत्रा प्राचीर्वषट्कुर्वन्ति असकृत्वोह्वयत् तव प्रत्यशृणोत् तत्कर्मणैव संवत्सरेण सर्वैर्यज्ञकृतभिरुपपर्यावर्तत तत्सर्वमात्मानमपरिवर्गमुपौहत् तस्मात् संवत्सरे सर्वे यज्ञकृतवोऽवरुध्यन्ते तस्मात् दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता एकहोत्रे बलिगं हरन्ति हरन्त्यस्मै प्रजाबलिम् ऐनमप्रतिख्यातं गच्छति य एवं वेद श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादपग्रस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని
ఒంటైరి కొంగు ముళ్ళు ఒనరగవేయరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో లంకె శ్రీ వెంకటేశ్వర నీలో మంగను లంకె శ్రీ వెంకటేశ్వర నీలో మంగను దీవించి అంకెల పాన్పు మీద అమరించరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని
सर्वमस्मिति सो बिभेत् सर्वं वै मायं प्रधक्षतीति स एतागश्चतुर्होदॄणात्मस्मरणानवस्यत् तानुजुहोत् तैर्वै स आत्मानमस्पृणोत् यदग्निहोत्रं जुहोति एकहोतारमेव तद्यज्ञः कर्तुमा आप्नोत्यग्निहोत्रम् सिन्धं चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति चतुर्होतारमेव तद्यज्ञः कर्तुमा आप्नोति दर्शपूर्णमासौ चत्वारि चात्मनोऽङ्गानि स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति समित्पञ्चमी पञ्चहोतारमेव तद्यज्ञः कर्तुमा आप्नोति चातुर्मास्यानि लोमछवीं मागं समस्थिमज्जानं तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति विर्जुहोति षड्होतारमेव तद्यज्ञः कर्तुमा आप्नोति पशुबन्धं स्तनाभाण्डौ शिष्णमवाञ्चं प्राणं तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति विर्जुहोति समित्सप्तमी सप्तहोतारमेव तद्यज्ञः कर्तुमा आप्नोति सौम्यमध्वरं सप्तचात्मनः शीर्षण्यान् प्राणान् स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति द्विर्जुहोति द्विर्निमा आष्टि विप्राश्नाति दशहोतारमेव तद्यज्ञः कर्तुमा आप्नोति संवत्सरं सर्वं चात्मानमपरिवर्गः स्पृणोति आदित्यस्य च सायुज्यं गच्छति पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा वेलयुनी कल्याण वेदिका कल्याण वेदिका मति नुंडी కలికి